नेपथ्य से दुर्वासा ऋषि के द्वारा शाप के रूप में यह श्लोक बोला गया। विचिन्तयन्ते यमनन्यमानसा तपोधनं वेत्सि न मामुपस्थितं स्मरेष्यते त्वां न सबोधितोऽपि सन् कथां प्रमातः प्रथमं कृतामिव। शिष्य के द्वारा यह श्लोक बोला गया है। यात्येकतोस्तशिखरं पतिरोषधीनाम् आविष्कृतोरुणपुरःसर एकतोर्क तेजोद्वयस्य युगपद्व्यसनोदयाभ्यां लोको नियम्यतैवात्मदशान्तरेषु अन्तर्हिते शशिनि सैव कुमुद्वती मे दृष्टिन्ननन्दयति संस्मरणीयशोभा इष्टप्रवासजनितान्यबलाजनस्य दुःखानि नूनमतिमात्र सुदुस्सहानि। प्रियंवदा संस्कृतम आश्रित्य श्लोक बोलती हैं। दोष्यन्ते नाहितं तेजो दधानां भूतये भुवः अवेहितनयां ब्रह्मन् अग्निगर्भां शमीमिव। द्वितीय शिष्य यह श्लोक बोलता है। क्षौमं केनचिदिन्दुपाण्डुतरुणा माङ्गल्यमाविष्कृतं नेष्ठ्योतश्चरणोपरागसुभगो लाख्यारसः केनचित् अन्येभ्यो वनदेवताकरतले आपर्वभागोत्थितैः दत्तान्याभरणानि नः किशलयोत् भेदप्रतिद्वन्द्विभिः। काश्यप जी के द्वारा बोला गया श्लोक। यास्यत्यद्य शकुन्तले ते हृदयं संस्पृष्टमोत्कण्ठया कण्ठस्तंवितबाष्पवृत्तिकलुषश्चिन्ताजडं दर्शनम् वैक्लव्यं मम तावदेदृशमिदं स्नेहादरण्यौकसा पीड्यन्ते गृहणा कथं नूतनया विश्लेषदुःखैर्न वै। काश्यपः ययातेरिव शर्मिष्ठा भर्तुर्बहुमता भव सुतं त्वमपि सम्राजं सेवपुरुमवाप्नुहि। काश्यपः अमिं वेदिं परितः क्लिप्तधिष्णयाः समिद्वन्तः प्रान्तसंस्तीर्णदर्भाः अपघ्नन्तो दुरितं हव्यगन्धैः वैतानास्त्वां वह्नयः पावयन्तो। काश्यपः पातुं न प्रथमं व्यवस्यति जलं योष्मास्वपीतेषु या नादते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येव कुसुमप्रसूतिसमये यस्या भवत्योत्सवः सेयं याति शकुन्तलापतिगृहं सर्वैरनुज्ञायताम्। कोयल के द्वारा आशीर्वचन। अनुमतगमना शकुन्तला
तरुभिरियं वनवासबन्धुभिः परवृतविरुतं कलं यथा प्रतिवचनीकृतमेभिरीदृशम्। आकाशे आकाश भाषित श्लोक। रम्यान्तरः कमलिनी हरितैः सरोभिः छायाद्रुमैर्नियमितार्कमयूखतापः भूयात्कुशेशयरजो मृदुरेणुरस्या शान्तानुकूलपवनस्य शिवस्य पंथा। प्रियंवदा के द्वारा कहा हुआ श्लोक। उद्गलितदर्भकबलामृग्यः परित्यक्तनर्तनामयूराः अपसृतपाण्डुपत्रा मुच्यन्त्यश्रोणीवलताः। काश्यपः संकल्पितं प्रथममेव मया तवार्थे भर्तारमात्मसदृशं सुकृतैर्गता त्वं चूतेन संश्रितवती नवमालिकेयम् अस्यामहं त्वयि च सम्प्रतिवेतचिन्तः। काश्यपः यस्य त्वया व्रणविरोपणमिङ्गुदीनां तैलं न्यषेच्यत मुखे कुशशोचिविद्धे श्यामाकमुष्टिपरिवर्धितको जाते सोऽयं न पुत्रकृतकः पदवीं मृगस्ते। काश्यपः उत्पक्ष्मणोर्नयनयोरुपरुद्धवृत्तिं बाष्पं कुरु स्थिरतया अनुबन्धम् अस्मिन्नलक्ष्यतनतोन्नतभूमिभागे मार्गे पदानि खलु ते विषमीभवन्ति। अनसूया के द्वारा कहा गया श्लोक। एषापि प्रियेण विना गमयति रजनीं विषाददीर्घतरां गुर्वपि विरहदुःखम् आशाबन्धः साहयते। काश्यपः अस्मान् साधु विचिन्त्य संयमधनानुच्चैः कुलं चात्मनः त्वय्यस्याः कथमप्यबान्धवकृतां स्नेहप्रवृत्तिं च तां सामान्यप्रतिपत्तिपूर्वकमियं दारेषु दृश्या त्वया भाग्यायत्तमतः परं न खलु तत् वाच्यं वधूबन्धुभिः। काश्यपः शुश्रूषस्व गुरून् कुरु प्रियसखे वृत्तिं सपत्नी जने भर्तुर्वे प्रकृतापि रोषणतया मा स्म प्रतिपङ्गमः भूयिष्ठं भव दक्षिणा परिजने भाग्येष्वनुत्सेकिनी यान्त्येवं गृहिणी पदं युवतयो मामाकुलस्याधयः। काश्यपः अभिजनवतो भर्तुः श्लाघ्ये स्थिता गृहिणी पदे विभव गुरुभिः कृत्यैस्तस्य प्रत्यक्षणमाकुला तनयमचिरात् प्राचीवार्कं प्रसूय च पावनं मम विरहजां न त्वं वत्से शुचं गणयिष्यसि। काश्यपः भूत्वा चिराय चतुरन्तमहे सपत्नी
दौष्यन्तेमप्रतिरथं तनयं निवेश्य भर्ता तदर्पितकुटुम्बभरेण सार्धं शान्ते करिष्यसि पदं पुनराश्रमेऽस्मिन्। काश्यपः शममेष्यति मम शोकः कथं नु वत्से त्वया रचेत पूर्वम् उटजद्वारविरूढं नेवारबलिं विलोकयतः। काश्यपः अर्थो हि कन्या परकीय एव तामद्य सम्प्रेष्य परे ग्रहीतुः जातो ममायं विशदप्रकामं प्रत्यर्पितन्यासैवान्तरात्मा। अभिज्ञान शाकुंतलम का भरत वाक्य। प्रवर्ततां प्रकृतिहिताय पार्थिवः सरस्वते श्रुतमहतां महीयतां ममापि च क्षपयतु नीललोहितः पुनर्भवं परिगत शक्तिरात्मभूः।